अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम्। अनेक वक्त्र नयनम् अनेक अद्भुत दर्शनम् अनेक दिव्य आभरणम् दिव्य अनेक उद्यत आयुधम्। अनेक वक्त्र नयनम् अनेक वक्त्र नयनम् अनेकाद्भुत दर्शनम् अनेकाद्भुत दर्शनम् अनेक दिव्याभरणम् अनेक दिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यानेकोद्यतायुधम्। अनेक वक्त्र नयनमनेकाद्भुत दर्शनम् अनेक वक्त्र नयनम् अनेकाद्भुत दर्शनम् अनेक दिव्याभरणम् दिव्यानेकोद्यतायुधम् अनेक दिव्याभरणम् दिव्यानेकोद्यतायुधम्। अनेक वक्त्र नयनमनेकाद्भुत दर्शनम् अनेक दिव्याभरणम् दिव्यानेकोद्यतायुधम्। अनेक वक्त्र नयनम् अनेकाद्भुत दर्शनम् अनेक दिव्याभरणम् दिव्यानेकोद्यतायुधम्।